नमो नमः। कूजन्तं रामरामेति मधुरं मधुराक्षरं आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। रामायण कथा तु रामायण काव्ये अति विस्तृततया वर्णिता, किन्तु तस्मिन्नेव काव्ये द्वित्रप्रसङ्गेषु रामायण कथा संक्षेपेण वर्ण्यते। तत्र सर्वप्रसिद्धमस्ति संक्षेपरामायणं मूलरामायणं, यत् बालकाण्डस्य प्रथमसर्गः भवति। ततः परं तृतीये सर्गे अपि रामायणकथा संक्षेपेण सङ्गृहीता। ततः अशोकवनिकायामपि आञ्जनेयः श्रीरामचरितं सीतादेवी यथा श्रुणुयात् तथा वृक्षे उपविष्टः सन् कथयति। अत्र वयं श्रीरामायणकथा कथं प्रादुरभूत्, कथम् अस्य काव्यस्य रचनम् अभवत् इति पश्यामः। ततः संक्षेपेण रामकथा या तृतीये सर्गे बालकाण्डस्य सङ्गृहीता, तान् श्लोकान् च श्रोष्यामः। तपोनिरतं नारदमहर्षिं श्रीवाल्मीकिमुनिः अपृच्छत्, ॐ तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् इति। अस्मिन् साम्प्रते लोके कः गुणवान्, कः वीर्यवान्, कस्मिन् एते कल्याणगुणाः सन्ति इति वाल्मीकिमहर्षेः प्रश्नः। श्रीनारदमुनिः तस्य उत्तरं प्रयच्छति, इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी इति। श्लोकादारभ्य श्रीरामस्य कल्याणगुणान् वर्णयति नारदमहर्षिः, ततः श्रीरामायणकथां च वर्णयति। अस्मिन् सर्गे 100 श्लोकाः सन्ति। ततः नारदमहर्षिः प्रतिष्ठते, वाल्मीकिमुनिः तमसानदीतीरं गच्छति स्नानाय। स्नानस्य अनन्तरं प्रत्यागमनावसरे वाल्मीकिमुनिः क्रौञ्चपक्षियुगलं पश्यति। कश्चन व्याधः तयोर्मध्ये पुमांसं पक्षिणं मारितवान्। तत् क्रूरं कर्म असहमानस्य वाल्मीकिमुनेः मुखात् अयं श्लोकः निर्गतः, मानुषादप्रतिष्ठां त्वम् अगमः शाश्वतीः समाः यत् क्रौञ्चमिथुनादेकम् अवधीः काममोहितम्। हे निषाद, त्वं चिरकालं यावत् प्रतिष्ठां नैव प्राप्नोषि, यतः क्रौञ्चमिथुनादेकं त्वं मारितवानसि इति। किमिदं व्याहृतं मया इति ततः परं चिन्तयन् वाल्मीकिमहर्षिः शिष्यान् वदति, शोकपीडितस्य मम मुखात् निःसृतं छन्दोबद्धं वाक्यम् इदं श्लोकरूपताम् आप्नोतु, काव्यरूपतामेव आप्नोतु, नान्यथा इति। तन्नाम यद्यपि शोकतप्तः अहं व्याहृतवान् किमपि, तद् मङ्गलकरमेव भवतु इति तस्य आशयः। तस्मिन् समये श्रीब्रह्मदेवः तत्र आविर्भूत्। ब्रह्मदेवः वाल्मीकिमहर्षिं वदति, अस्मिन् काव्ये अङ्किता तव वाक् कदापि अनृता न भवेत्, त्वया चिन्ता न कार्या, पुण्यां रामकथां कुरु इति आदेशं च ददाति। ततः तृतीयसर्गः भवति। द्वितीयसर्गे ब्रह्मदेवस्य आगमनम् इति वृत्तान्तम् उक्तम्। तृतीयसर्गे समाधिस्थः सन् स्वयोगबलेन
यथावत् रामायणचरितं सम्पश्यति वाल्मीकि महर्षिः। रामायण वृत्तान्तस्य साक्षात्कारं करोति। अस्मिन् तृतीये सर्गे अपि संक्षेपेण रामायणी कथा वर्ण्यते। ततः चतुर्थे सर्गे चतुर्विंशति सहस्रस्य श्लोकानां निर्माणं लवकुशाभ्यां पाठयति श्री वाल्मीकि महर्षिः इति अयं विषयः वर्णितः। अधुना तृतीये सर्गे ध्यानगतेन वाल्मीकिमुनिना दृष्टा रामायणी कथा कैश्चित् श्लोकैः या कथा उक्ता तान् श्लोकान् वयं श्रोष्यामः। इदम् अत्र स्मर्तव्यं यत् तस्मिन् काले श्रीरामस्य काले एव वाल्मीकिमहर्षिः एतत् काव्यं निबद्धवान्। तथापि त्रिकालदर्शी भवति मुनिः इति हेतोः प्रवृत्तं प्रवर्तमानम् अनागतं च सर्वमपि पश्यति तस्यां ध्यानावस्थायां श्री वाल्मीकिमहर्षिः। जन्मरामस्य सुमहद्वीर्यं सर्वानुकूलतां लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलतां नानाचित्राः कथाश्चान्याः विश्वामित्रसहायने जानक्याश्च विवाहं च धनुषश्च विभेदनं रामरामविवादं च गुणान् दाशरथेस्तथा तथाभिषेकं रामस्य कैकेय्या दुष्टभावतां विघातं चाभिषेकस्य रामस्य च विवासनं राज्ञः शोकं विलापं च परलोकस्य चाश्रयं प्रकृतीनां विषादं च प्रकृतीनां विसर्जनं निषादाधिपसंवादं सूतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनं भरद्वाजाभ्यनुज्ञानात् चित्रकूटस्य दर्शनं वास्तुकर्मनिवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियां पादुकाग्राभिषेकं च नन्दिग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासमाख्यां च अङ्गरागस्य चार्पणं दर्शनं चाप्यगस्त्यस्य धनुषो ग्रहणं तथा शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोः उत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणं कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनं शबरीदर्शनं चैव फलमूलाशनं तथा प्रलापं चैव पम्पायां हनुमद्दर्शनं तथा ऋष्यमूकस्य गमनं सुग्रीवेण समागमं प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहं वालिप्रमथनं चैव सुग्रीवप्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनं कोपं राघवसिंहस्य बलानामुपसङ्ग्रहम् दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्य बिलदर्शनं प्रायोपवेशनं चैव सम्पातेश्चापि दर्शनं पर्वतारोहणं चैव सागरस्यापि लङ्घनं समुद्रवचनाच्चैव
मैनाकस्य च दर्शनम् राक्षसी तर्जनम् चैव छायाग्राहस्य दर्शनम् सिंहिकायाश्च निधनम् लंकामलय दर्शनम् रात्रौ लंका प्रवेशम् च एकस्यापि विचिन्तनम् आपान भूमिगमनम् अवरोधस्य दर्शनम् दर्शनम् रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानम् सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानम् च सीतायाश्चापि भाषणम् राक्षसीतर्जनम् चैव त्रिजटास्वप्नदर्शनम् मणिप्रदानम् सीतायाः वृक्षभङ्गम् तथैव च राक्षसीविद्रवम् चैव किङ्कराणाम् निबर्हणम् ग्रहणम् वायुसूनोश्च लङ्काताःभिगर्जनम् प्रतिप्लवनमेवाथ मधूनाम् हरणम् तथा राघवाश्वासनम् चैव मणिनिर्यातनम् तथा सङ्गमम् च समुद्रेण नलसेतोश्च बन्धनम् प्रतारम् च समुद्रस्य रात्रौ लङ्कावरोधनम् विभीषणेन संसर्गम् वधोपायनिवेदनम् कुम्भकर्णस्य निधनम् मेघनादनिबर्हणम् रावणस्य विनाशम् च सीतावाप्तिम् अरेः पुरे विभीषणाभिषेकम् च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनम् भरद्वाजसमागमम् प्रेषणम् वायुपुत्रस्य भरतेन समागमम् रामाभिषेकाभ्युदयम् सर्वसैन्यविसर्जनम् स्वराष्ट्ररञ्जनम् चैव वैदेह्याश्च विसर्जनम् अनागतम् च यत्किञ्चित् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणकथा लोकेषु प्रचरिष्यति।